श्रीगुरुव्यो नमः हरिः वो वक्रतुमगाकाय कोटिसूर्यशमप्रभा निर्विघ्नं गुरुमेव देव सर्वकार्येषु सर्वथा अगजानन बद्मतं गजाननमगर्निशम् अनेकदन्तं भक्तानां येकदन्तं उपाश्मके एकविंशति पत्रपूजय ॐ भूमापुत्राय नमः माचीपत्रं समर्पयामि ॐ हेरम्बाय नमः बृहदीपत्रं समर्पयामि ॐ लम्बोदराय नमः बिल्ब्वपत्रं समर्पयामि एकविंशति पुष्पपूजय ॐ पान् ॐ पञ्जा गणपतये नमः पुन्नागपुष्पं समर्पयामि ॐ महागणपतये नमः मन्तारपुष्पं समर्पयामि ॐ तीरगणपतये नमः धाडिमीपुष्पं समर्पयामि एक विंशति दूर्वायुक्म पूजा ओम गणाधिपाय नमग दूर्वायुक्म समर्पया ओम पाशाकुशतलाय नग दूर्वायुक्म समर्पयामी श्रीविनय अष्टोत्र शवलीकाय नमग ओम वेक्नराजा नमग ओं गौरीपुत्रा नम ॐ नानाविधपर्मलपत्रपुष्पां समर्पयामि विनाय गने विनयतीर्पवने वेलमुगतोणे ज्ञानमुदल् वने विनाय गण विनैति पवनि गुणानिधि गुरुवे Tit,